जीवन् समुक्तः खलु बाणत्वम् वृषभत्वमर्धवपुषा भार्या त्वमाजापते घोणित्वम् सखिता मृदङ्गवहता चेत्यादिरूपम् दधौ त्वत्पादेन अर्पणम् च कृतवान् त्वद्देह भागो हरिः पूज्यात् पूज्यतरस्य एव हि न चेत् कोवातदन्योधिक जनन मृतियुता सेवया देवता सुखलेश संशय नास्ति तत्र अजनिम मृत भजन्ते यह इह धन्या लभन्ते शिव तव परिचर्या सन्निधानाय गौर्या भव मम गुणधुर्याम् बुद्धिकन्याम् प्रदास्ये सकलभुवनबन्धो भुवन सच्चिदानन्द सिन्धो सदय हृदय गेहे सर्वदा संवसत्वम् जलधिमथन दक्षो नैव पातालभेदी न च वनमृगयाम् नैव लुब्धप्रवीणः अशनकुसुमभूषावस्त्रमुख्यां सपर्याम् कथय कथमहं ते कल्पया